वसुभिश्चराम यहमा आदित्यै ऋत विश्वदे एवैः अहम् मित्रावरुणो भावि भर्म्यहमिन्द्राग्नि अहमश्विनो भा अहम् सोममाहनसं बिभर्म्यहं त्वष्टा आरमुत पूषणं भगम् अहं दधामि द्रविणं हविष्मते सुप्राव्ये ए ए ए यजमानाय सुन्वते अहं राष्ट्री संगमनी वसूनां चिकितुषी प्रथमा यज्ञियानाम् ताम् मा देवाव्यदधुः पुरुत्रा भूरिस्थात्राम् भूर्या वेशयन्तीम् मयासो अन्नमत्तियो विपश्यति यः प्राणितिय ईं शृणोत्युक्तम् अमन्तवो मान्त उपक्षीयन्ते श्रुधिश्रुतश्रद्धिवन्ते वदामि अहमेव स्वयमिदं वदामि जुष्टं देवेभिरुतमानुषेभिः यं कामयेतन्तमुग्रं कृणोमि तं ब्रह्माणन्तमृषन्तं सुमेधाम् अहं रुद्राय धनुरातनो मे ब्रह्मद्विषे शरवे हन्तवा अहं जनाय समदं कृणोम्यहन्द्या वा पृथिवी आविवेश अहं सुवे पितरमस्य मूर्धन्ममयो निरप्स्वा अन्तः समुद्रे ततो वितिष्ठे भुवनानु विश्वोतामुन्द्यां वश्मनोपस्पृशामि अहमेव वात इव प्रवाम्यारभमाणा भुवनानि विश्वा परो दिवा पर एना पृथिव्यै तावती महिना संबभूव ॐ शान्तिः शान्तिः शान्तिः।